अथ श्री गोपाल सतनाम स्तोत्रम्। ॐ गोपालो गोपतिर्गोप्ता गोविन्दो गोकुलप्रियः गम्भीरो गगनो गोपी प्राणभृत् प्राणधारकः पतितानन्दनो नन्दी नन्दीशः कंसशूदनः नारायणो नरत्राता नरकार्णवतारकः नवनीतप्रियो नेता नवीनघनसुन्दरः नवबालकवात्सल्यो ललितानन्दतत्परः पुरुषार्थप्रदः प्रेम प्रवीणः परमाकृतिः करुणः करुणानाथः कैवल्यसुखदायकः कदम्बकुसुमावेशी कदम्बवनमन्दिरः कादम्बीविमदामोद घूर्णलोचनपङ्कजः कामी कान्तकलानन्दी कान्तः कामनिधिः कविः कौमोदकी गदापाणिः कवीन्द्रो गतिमान् हरः कमलेशः कलानाथः कैवल्यः सुखसागरः केशवः केशिहाकेशः कलिकल्मषनाशनः कृपालुः करुणासेवी कृपोन्मीलितलोचनः स्वच्छन्दः सुन्दरः सुन्दः सुरवृन्दनिसेवितः सर्वज्ञः सर्वदोदाता सर्वपापविनाशनः सर्व आह्लादकरः सर्वः सर्ववेदविदां प्रभुः वेदान्तवेद्यो वेदात्मा वेदप्राणकरो विभुः विश्वात्मा विश्वविद्विश्व प्राणदो विश्ववन्दितः विश्वेशः शमनस्त्राता विश्वेश्वरसुखप्रदः विश्वदो विश्वहारी च पूरकः करुणानिधिः धनेशो धनदो धन्वी धीरो धीरजनप्रियः धरासुखप्रदो धाता धुरधरान्तकरो धरः रमानाथो रमानन्दो रसज्ञो हृदयास्पदः रसिको रासदो रासि रासानन्दकरो रसः राधिका राधितो राधा प्राणेशः प्रेमसागरः नाम्नां शतं समासेन तव स्नेहात् प्रकाशितम् अप्रकाश्यमयं मन्त्रो गोपनीयः प्रयत्नतः यस्य तस्यैकपठनात् सर्वविद्यानिधिर्भवेत् पूजयित्वा दयानाथं ततः स्तोत्रमुदीरयेत् पठनाद्देव देवेशि भोगमुक्तफलं लभेत् सर्वपापविनिर्मुक्तः सर्वदेवाधिपो भवेत् जपलक्ष्येण सिद्धं स्यात् सत्यं सत्यं न संशयः किमुक्तेनैव बहुना विष्णुतुल्यो भवेन्नरः। ॐ गोपालो गोपतिर्गोप्ता गोविन्दो गोकुलप्रियः गम्भीरो गगनो गोपी प्राणभृत् प्राणधारकः पतितानन्दनो नन्दी नन्दीशः कंसशूदनः नारायणो नरत्राता नरकार्णवतारकः नवनीतप्रियो नेता नवीनघनसुन्दरः नवबालकवात्सल्यो ललितानन्दतत्परः पुरुषार्थप्रदः प्रेम प्रवीणः परमाकृतिः करुणः करुणानाथः कैवल्यसुखदायकः कदम्बकुसुमावेशी कदम्बवनमन्दिरः कादम्बीविमदामोद घूर्णलोचनपङ्कजः कामी कान्तकलानन्दी कान्तः कामनिधिः कविः कौमोदकी गदापाणिः कवीन्द्रो गतिमान् हरः कमलेशः कलानाथः कैवल्यः सुखसागरः केशवः केशिहाकेशः कलिकल्मषनाशनः कृपालुः करुणासेवी कृपोन्मीलितलोचनः स्वच्छन्दः सुन्दरः सुन्दः सुरवृन्दनिसेवितः सर्वज्ञः सर्वदोदाता सर्वपापविनाशनः। सर्व आह्लादकरः सर्वः सर्ववेदविदां प्रभुः। वेदान्तवेद्यो वेदात्मा वेदप्राणकरो विभुः। विश्वात्मा विश्वविद्विश्व प्राणदो विश्ववन्दितः। विश्वेशः शमनस्त्राता विश्वेश्वरसुखप्रदः। विश्वदो विश्वहारी च पूरकः करुणानिधिः। धनेशो धनदो धन्वी धीरो धीरजनप्रियः। धरासुखप्रदो धाता धुरधरान्तकरो धरः। रमानाथो रमानन्दो रसज्ञो हृदयास्पदः। रसिको रासदो रासि रासानन्दकरो रसः। राधिका राधितो राधा प्राणेशः प्रेमसागरः। नाम्नां सतं समासेन तव स्नेहात् प्रकाशितम्। अप्रकाश्यमयं मन्त्रो गोपनीयः प्रयत्नतः। यस्य तस्यैकपठनात् सर्वविद्यानिधिर्भवेत्। पूजयित्वा दयानाथं ततः स्तोत्रमुदीरयेत्। पठनाद्देव देवेशि भोगमुक्तफलं लभेत्। सर्वपापविनिर्मुक्तः सर्वदेवाधिपो भवेत्। जपलक्ष्येण सिद्धं स्यात् सत्यं सत्यं न संशयः। किमुक्तेनैव बहुना विष्णुतुल्यो भवेन्नरः। ॐ गोपालो गोपतिर्गोप्ता गोविन्दो गोकुलप्रियः। गम्भीरो गगनो गोपी प्राणभृत् प्राणधारकः। पतितानन्दनो नन्दी नन्दीशः कंसशूदनः। नारायणो नरत्राता नरकार्णवतारकः। नवनीतप्रियो नेता नवीनघनसुन्दरः। नवबालकवात्सल्यो ललितानन्दतत्परः। पुरुषार्थप्रदः प्रेम प्रवीणः परमाकृतिः। करुणः करुणानाथः कैवल्यसुखदायकः। कदम्बकुसुमावेशी कदम्बवनमन्दिरः। कादम्बीविमदामोद घूर्णलोचनपङ्कजः। कामी कान्तकलानन्दी कान्तः कामनिधिः कविः। कौमोदकी गदापाणिः कवीन्द्रो गतिमान् हरः। कमलेशः कलानाथः कैवल्यः सुखसागरः। केशवः केशिहा केशः कलिकल्मषनाशनः। कृपालुः करुणासेवी कृपोन्मीलितलोचनः। स्वच्छन्दः सुन्दरः सुन्दः सुरवृन्दनिसेवितः। सर्वज्ञः सर्वदो दाता सर्वपापविनाशनः। सर्व आह्लादकरः सर्वः सर्ववेदविदां प्रभुः। वेदान्तवेद्यो वेदात्मा वेदप्राणकरो विभुः। विश्वात्मा विश्वविद्विश्व प्राणदो विश्ववन्दितः। विश्वेशः शमनस्त्राता विश्वेश्वरसुखप्रदः। विश्वदो विश्वहारी च पूरकः करुणानिधिः। धनेशो धनदो धन्वी धीरो धीरजनप्रियः। धरासुखप्रदो धाता धुरधरान्तकरो धरः। रमानाथो रमानन्दो रसज्ञो हृदयास्पदः। रसिको रासदो रासि रासानन्दकरो रसः। राधिका राधितो राधा प्राणेशः प्रेमसागरः। नाम्नां सतं समासेन तव स्नेहात् प्रकाशितम्। अप्रकाश्यमयं मन्त्रो गोपनीयः प्रयत्नतः। यस्य तस्यैकपठनात् सर्वविद्यानिधिर्भवेत्। पूजयित्वा दयानाथं ततः स्तोत्रमुदीरयेत्। पठनाद्देव देवेशि भोगमुक्तफलं लभेत्। सर्वपापविनिर्मुक्तः सर्वदेवाधिपो भवेत्। जपलक्ष्येण सिद्धं स्यात् सत्यं सत्यं न संशयः। किमुक्तेनैव बहुना विष्णुतुल्यो भवेन्नरः। ॐ। गोपालो गोपतिर्गोप्ता गोविन्दो गोकुलप्रियः। गम्भीरो गगनो गोपी प्राणभृत्प्राणधारकः। पतितानन्दनो नन्दी नन्दीशः कंसशूदनः। नारायणो नरत्राता नरकार्णवतारकः। नवनीतप्रियो नेता नवीनघनसुन्दरः। नवबालकवात्सल्यो ललितानन्दतत्परः। पुरुषार्थप्रदः प्रेम प्रवीणः परमाकृतिः। करुणः करुणानाथः कैवल्यसुखदायकः। कदम्बकुसुमावेशी कदम्बवनमन्दिरः। कादम्बीविमदामोद घूर्णलोचनपङ्कजः। कामी कान्तकलानन्दी कान्तः कामनिधिः कविः। कौमोदकी गदापाणिः कवीन्द्रो गतिमान् हरः। कमलेशः कलानाथः कैवल्यः सुखसागरः। केशवः केशिहाकेशः कलिकल्मषनाशनः। कृपालुः करुणासेवी कृपोन्मीलितलोचनः। स्वच्छन्दः सुन्दरः सुन्दः सुरवृन्दनिसेवितः। सर्वज्ञः सर्वदो दाता सर्वपापविनाशनः। सर्व आह्लादकरः सर्वः सर्ववेदविदां प्रभुः। वेदान्तवेद्यो वेदात्मा वेदप्राणकरो विभुः। विश्वात्मा विश्वविद्विश्व प्राणदो विश्ववन्दितः। विश्वेशः शमनस्त्राता विश्वेश्वरसुखप्रदः। विश्वदो विश्वहारी च पूरकः करुणानिधिः। धनेशो धनदो धन्वी धीरो धीरजनप्रियः। धरासुखप्रदो धाता धुरधरान्तकरो धरः। रमानाथो रमानन्दो रसज्ञो हृदयास्पदः। रसिको रासदो रासि रासानन्दकरो रसः। राधिका राधितो राधा प्राणेशः प्रेमसागरः। नाम्नां सतं समासेन तव स्नेहात् प्रकाशितम्। अप्रकाश्यमयं मन्त्रो गोपनीयः प्रयत्नतः। यस्य तस्यैकपठनात् सर्वविद्यानिधिर्भवेत्। पूजयित्वा दयानाथं ततः स्तोत्रमुदीरयेत्। पठनाद्देव देवेशि भोगमुक्तफलं लभेत्। सर्वपापविनिर्मुक्तः सर्वदेवाधिपो भवेत्। जपलक्ष्येण सिद्धं स्यात् सत्यं सत्यं न संशयः। किमुक्तेनैव बहुना विष्णुतुल्यो भवेन्नरः। ॐ गोपालो गोपतिर्गोप्ता गोविन्दो गोकुलप्रियः। गम्भीरो गगनो गोपी प्राणभृत्प्राणधारकः। पतितानन्दनो नन्दी नन्दीशः कंसशूदनः। नारायणो नरत्राता नरकार्णवतारकः। नवनीतप्रियो नेता नवीनघनसुन्दरः। नवबालकवात्सल्यो ललितानन्दतत्परः। पुरुषार्थप्रदः प्रेम प्रवीणः परमाकृतिः। करुणः करुणानाथः कैवल्यसुखदायकः। कदम्बकुसुमावेशी कदम्बवनमन्दिरः। कादम्बीविमदामोद घूर्णलोचनपङ्कजः। कामी कान्तकलानन्दी कान्तः कामनिधिः कविः। कौमोदकी गदापाणिः कवीन्द्रो गतिमान् हरः। कमलेशः कलानाथः कैवल्यः सुखसागरः। केशवः केशिहाकेशः कलिकल्मषनाशनः। कृपालुः करुणासेवी कृपोन्मीलितलोचनः। स्वच्छन्दः सुन्दरः सुन्दः सुरवृन्दनिसेवितः। सर्वज्ञः सर्वदो दाता सर्वपापविनाशनः। सर्व आह्लादकरः सर्वः सर्ववेदविदां प्रभुः। वेदान्तवेद्यो वेदात्मा वेदप्राणकरो विभुः। विश्वात्मा विश्वविद्विश्व प्राणदो विश्ववन्दितः। विश्वेशः शमनस्त्राता विश्वेश्वरसुखप्रदः। विश्वदो विश्वहारी च पूरकः करुणानिधिः। धनेशो धनदो धन्वी धीरो धीरजनप्रियः। धरासुखप्रदो धाता धुरधरान्तकरो धरः। रमानाथो रमानन्दो रसज्ञो हृदयास्पदः। रसिको रासदो रासि रासानन्दकरो रसः। राधिका राधितो राधा प्राणेशः प्रेमसागरः। नाम्नां सतं समासेन तव स्नेहात् प्रकाशितम्। अप्रकाश्यमयं मन्त्रो गोपनीयः प्रयत्नतः। यस्य तस्यैकपठनात् सर्वविद्यानिधिर्भवेत्। पूजयित्वा दयानाथं ततः स्तोत्रमुदीरयेत्। पठनाद्देव देवेशि भोगमुक्तफलं लभेत्। सर्वपापविनिर्मुक्तः सर्वदेवाधिपो भवेत्। जपलक्षेण सिद्धं स्यात् सत्यं सत्यं न संशयः। किमुक्तेनैव बहुना विष्णुतुल्यो भवेन्नरः। ॐ गोपालो गोपतिर्गोप्ता गोविन्दो गोकुलप्रियः। गम्भीरो गगनो गोपी प्राणभृत्प्राणधारकः। पतितानन्दनो नन्दी नन्दीशः कंसशूदनः। नारायणो नरत्राता नरकार्णवतारकः। नवनीतप्रियो नेता नवीनघनसुन्दरः। नवबालकवात्सल्यो ललितानन्दतत्परः। पुरुषार्थप्रदः प्रेम प्रवीणः परमाकृतिः। करुणः करुणानाथः कैवल्यसुखदायकः। कदम्बकुसुमावेशी कदम्बवनमन्दिरः। कादम्बीविमदामोद घूर्णलोचनपङ्कजः। कामी कान्तकलानन्दी कान्तः कामनिधिः कविः। कौमोदकी गदापाणिः कवीन्द्रो गतिमान् हरः। कमलेशः कलानाथः कैवल्यः सुखसागरः। केशवः केशिहा केशः कलिकल्मषनाशनः। कृपालुः करुणासेवी कृपोन्मीलितलोचनः। स्वच्छन्दः सुन्दरः सुन्दः सुरवृन्दनिसेवितः। सर्वज्ञः सर्वदोदाता सर्वपापविनाशनः। सर्व आह्लादकरः सर्वः सर्ववेदविदां प्रभुः। वेदान्तवेद्यो वेदात्मा वेदप्राणकरो विभुः। विश्वात्मा विश्वविद्विश्व प्राणदो विश्ववन्दितः। विश्वेशः शमनस्त्राता विश्वेश्वरसुखप्रदः। विश्वदो विश्वहारी च पूरकः करुणानिधिः। धनेशो धनदो धन्वी धीरो धीरजनप्रियः। धरासुखप्रदो धाता धुरधरान्तकरो धरः। रमानाथो रमानन्दो रसज्ञो हृदयास्पदः। रसिको रासदो रासि रासानन्दकरो रसः। राधिका राधितो राधा प्राणेशः प्रेमसागरः। नाम्नां सतं समासेन तव स्नेहात् प्रकाशितम्। अप्रकाश्यमयं मन्त्रो गोपनीयः प्रयत्नतः। यस्य तस्यैकपठनात् सर्वविद्यानिधिर्भवेत्। पूजयित्वा दयानाथं ततः स्तोत्रमुदीरयेत्। पठनाद्देव देवेशि भोगमुक्तफलं लभेत्। सर्वपापविनिर्मुक्तः सर्वदेवाधिपो भवेत्। जपलक्षेण सिद्धं स्यात् सत्यं सत्यं न संशयः। किमुक्तेनैव बहुना विष्णुतुल्यो भवेन्नरः। ॐ गोपालो गोपतिर्गोप्ता गोविन्दो गोकुलप्रियः। गम्भीरो गगनो गोपी प्राणभृत्प्राणधारकः। पतितानन्दनो नन्दी नन्दीशः कंसशूदनः। नारायणो नरत्राता नरकार्णवतारकः। नवनीतप्रियो नेता नवीनघनसुन्दरः। नवबालकवात्सल्यो ललितानन्दतत्परः। पुरुषार्थप्रदः प्रेम प्रवीणः परमाकृतिः। करुणः करुणानाथः कैवल्यसुखदायकः। कदम्बकुसुमावेशी कदम्बवनमन्दिरः। कादम्बीविमदामोद घूर्णलोचनपङ्कजः। कामी कान्तकलानन्दी कान्तः कामनिधिः कविः। कौमोदकी गदापाणिः कवीन्द्रो गतिमान् हरः। कमलेशः कलानाथः कैवल्यः सुखसागरः। केशवः केशिहा केशः कलिकल्मषनाशनः। कृपालुः करुणासेवी कृपोन्मीलितलोचनः। स्वच्छन्दः सुन्दरः सुन्दः सुरवृन्दनिसेवितः। सर्वज्ञः सर्वदो दाता सर्वपापविनाशनः। सर्व आह्लादकरः सर्वः सर्ववेदविदां प्रभुः। वेदान्तवेद्यो वेदात्मा वेदप्राणकरो विभुः। विश्वात्मा विश्वविद्विश्व प्राणदो विश्ववन्दितः। विश्वेशः शमनस्त्राता विश्वेश्वरसुखप्रदः। विश्वदो विश्वहारी च पूरकः करुणानिधिः। धनेशो धनदो धन्वी धीरो धीरजनप्रियः। धरासुखप्रदो धाता धुरधरान्तकरो धरः। रमानाथो रमानन्दो रसज्ञो हृदयास्पदः। रसिको रासदो राशि रासानन्दकरो रसः। राधिका राधितो राधा प्राणेशः प्रेमसागरः। नाम्नां सतं समासेन तव स्नेहात् प्रकाशितम्। अप्रकाश्यमयं मन्त्रो गोपनीयः प्रयत्नतः। यस्य तस्यैकपठनात् सर्वविद्यानिधिर्भवेत्। पूजयित्वा दयानाथं ततः स्तोत्रमुदीरयेत्। पठनाद्देव देवेशि भोगमुक्तफलं लभेत्। सर्वपापविनिर्मुक्तः सर्वदेवाधिपो भवेत्। जपलक्ष्येण सिद्धं स्यात् सत्यं सत्यं न संशयः। किमुक्तेनैव बहुना विष्णुतुल्यो भवेन्नरः। ॐ गोपालो गोपतिर्गोप्ता गोविन्दो गोकुलप्रियः। गम्भीरो गगनो गोपी प्राणभृत्प्राणधारकः। पतितानन्दनो नन्दी नन्दीशः कंसशूदनः। नारायणो नरत्राता नरकार्णवतारकः। नवनीतप्रियो नेता नवीनघनसुन्दरः। नवबालकवात्सल्यो ललितानन्दतत्परः। पुरुषार्थप्रदः प्रेम प्रवीणः परमाकृतिः। करुणः करुणानाथः कैवल्यसुखदायकः। कदम्बकुसुमावेशी कदम्बवनमन्दिरः। कादम्बीविमदामोद घूर्णलोचनपङ्कजः। कामी कान्तकलानन्दी कान्तः कामनिधिः कविः। कौमोदकी गदापाणिः कवीन्द्रो गतिमान् हरः। कमलेशः कलानाथः कैवल्यः सुखसागरः। केशवः केशिहा केशः कलिकल्मषनाशनः। कृपालुः करुणासेवी कृपोन्मीलितलोचनः। स्वच्छन्दः सुन्दरः सुन्दः सुरवृन्दनिसेवितः। सर्वज्ञः सर्वदो दाता सर्वपापविनाशनः। सर्व आह्लादकरः सर्वः सर्ववेदविदां प्रभुः। वेदान्तवेद्यो वेदात्मा वेदप्राणकरो विभुः। विश्वात्मा विश्वविद्विश्व प्राणदो विश्ववन्दितः। विश्वेशः शमनस्त्राता। विश्वेश्वरसुखप्रदः। विश्वदो विश्वहारी च पूरकः करुणानिधिः। धनेशो धनदो धन्वी धीरो धीरजनप्रियः। धरासुखप्रदो धाता धुरधरान्तकरो धरः। रमानाथो रमानन्दो रसज्ञो हृदयास्पदः। रसिको रासदो रासि रासानन्दकरो रसः। राधिका राधितो राधा प्राणेशः प्रेमसागरः। नाम्नां सतं समासेन तव स्नेहात् प्रकाशितम्। अप्रकाश्यमयं मन्त्रो गोपनीयः प्रयत्नतः। यस्य तस्यैकपठनात् सर्वविद्यानिधिर्भवेत्। पूजयित्वा दयानाथं ततः स्तोत्रमुदीरयेत्। पठनाद्देव देवेशि भोगमुक्तफलं लभेत्। सर्वपापविनिर्मुक्तः सर्वदेवाधिपो भवेत्। जपलक्ष्येण सिद्धं स्यात् सत्यं सत्यं न संशयः। किमुक्तेनैव बहुना विष्णुतुल्यो भवेन्नरः। ॐ गोपालो गोपतिर्गोप्ता गोविन्दो गोकुलप्रियः। गम्भीरो गगनो गोपी प्राणभृत् प्राणधारकः। पतितानन्दनो नन्दी नन्दीशः कंसशूदनः। नारायणो नरत्राता नरकार्णवतारकः। नवनीतप्रियो नेता नवीनघनसुन्दरः। नवबालकवात्सल्यो ललितानन्दतत्परः। पुरुषार्थप्रदः प्रेम प्रवीणः परमाकृतिः। करुणः करुणानाथः कैवल्यसुखदायकः। कदम्बकुसुमावेशी कदम्बवनमन्दिरः। कादम्बीविमदामोद घूर्णलोचनपङ्कजः। कामी कान्तकलानन्दी कान्तः कामनिधिः कविः। कौमोदकी गदापाणिः कवीन्द्रो गतिमान् हरः। कमलेशः कलानाथः कैवल्यः सुखसागरः। केशवः केशिहा केशः कलिकल्मषनाशनः। कृपालुः करुणासेवी कृपोन्मीलितलोचनः। स्वच्छन्दः सुन्दरः सुन्दः सुरवृन्दनिसेवितः। सर्वज्ञः सर्वदो दाता सर्वपापविनाशनः। सर्व आह्लादकरः सर्वः सर्ववेदविदां प्रभुः। वेदान्तवेद्यो वेदात्मा वेदप्राणकरो विभुः। विश्वात्मा विश्वविद्विश्व प्राणदो विश्ववन्दितः। विश्वेशः शमनस्त्राता विश्वेश्वरसुखप्रदः। विश्वदो विश्वहारी च पूरकः करुणानिधिः। धनेशो धनदो धन्वी धीरो धीरजनप्रियः। धरासुखप्रदो धाता धुरधरान्तकरो धरः। रमानाथो रमानन्दो रसज्ञो हृदयास्पदः। रसिको रासदो रासि रासानन्दकरो रसः। राधिका राधितो राधा प्राणेशः प्रेमसागरः। नाम्नां सतं समासेन तव स्नेहात् प्रकाशितम्। अप्रकाश्यमयं मन्त्रो गोपनीयः प्रयत्नतः। यस्य तस्यैकपठनात् सर्वविद्यानिधिर्भवेत्। पूजयित्वा दयानाथं ततः स्तोत्रमुदीरयेत्। पठनाद्देव देवेशि भोगमुक्तफलं लभेत्। सर्वपापविनिर्मुक्तः सर्वदेवाधिपो भवेत्। जपलक्ष्येण सिद्धं स्यात् सत्यं सत्यं न संशयः। किमुक्तेनैव बहुना विष्णुतुल्यो भवेन्नरः। ॐ गोपालो गोपतिर्गोप्ता गोविन्दो गोकुलप्रियः। गम्भीरो गगनो गोपी प्राणभृत् प्राणधारकः। पतितानन्दनो नन्दी नन्दीशः कंसशूदनः। नारायणो नरत्राता नरकार्णवतारकः। नवनीतप्रियो नेता नवीनघनसुन्दरः। नवबालकवात्सल्यो ललितानन्दतत्परः। पुरुषार्थप्रदः प्रेम प्रवीणः परमाकृतिः। करुणः करुणानाथः कैवल्यसुखदायकः। कदम्बकुसुमावेशी कदम्बवनमन्दिरः। कादम्बीविमदामोद घूर्णलोचनपङ्कजः। कामी कान्तकलानन्दी कान्तः कामनिधिः कविः। कौमोदकी गदापाणिः कवीन्द्रो गतिमान् हरः। कमलेशः कलानाथः कैवल्यः सुखसागरः। केशवः केशिहाकेशः कलिकल्मषनाशनः। कृपालुः करुणासेवी कृपोन्मीलितलोचनः। स्वच्छन्दः सुन्दरः सुन्दः सुरवृन्दनिसेवितः। सर्वज्ञः सर्वदो दाता सर्वपापविनाशनः। सर्व आह्लादकरः सर्वः सर्ववेदविदां प्रभुः। वेदान्तवेद्यो वेदात्मा वेदप्राणकरो विभुः। विश्वात्मा विश्वविद्विश्व प्राणदो विश्ववन्दितः। विश्वेशः शमनस्त्राता विश्वेश्वरसुखप्रदः। विश्वदो विश्वहारी च पूरकः करुणानिधिः। धनेशो धनदो धन्वी धीरो धीरजनप्रियः। धरासुखप्रदो धाता धुरधरान्तकरो धरः। रमानाथो रमानन्दो रसज्ञो हृदयास्पदः। रसिको रासदो रासि रासानन्दकरो रसः। राधिका राधितो राधा प्राणेशः प्रेमसागरः। नाम्नां शतं समासेन तव स्नेहात् प्रकाशितम्। अप्रकाश्यमयं मन्त्रो गोपनीयः प्रयत्नतः। यस्य तस्यैकपठनात् सर्वविद्यानिधिर्भवेत्। पूजयित्वा दयानाथं ततः स्तोत्रमुदीरयेत्। पठनाद्देव देवेशि भोगमुक्तफलं लभेत्। सर्वपापविनिर्मुक्तः सर्वदेवाधिपो भवेत्। जपलक्ष्येण सिद्धं स्यात् सत्यं सत्यं न संशयः। किमुक्तेनैव बहुना विष्णुतुल्यो भवेन्नरः। ॐ गोपालो गोपतिर्गोप्ता गोविन्दो गोकुलप्रियः। गम्भीरो गगनो गोपी प्राणभृत् प्राणधारकः। पतितानन्दनो नन्दी नन्दीशः कंससूदनः। नारायणो नरत्राता नरकार्णवतारकः। नवनीतप्रियो नेता नवीनघनसुन्दरः। नवबालकवात्सल्यो ललितानन्दतत्परः। पुरुषार्थप्रदः प्रेम प्रवीणः परमाकृतिः। करुणः करुणानाथः कैवल्यसुखदायकः। कदम्बकुसुमावेशी कदम्बवनमन्दिरः। कादम्बीविमदामोद घूर्णलोचनपङ्कजः। कामी कान्तकलानन्दी कान्तः कामनिधिः कविः। कौमोदकी गदापाणिः कवीन्द्रो गतिमान् हरः। कमलेशः कलानाथः कैवल्यः सुखसागरः। केशवः केशिहाकेशः कलिकल्मषनाशनः। कृपालुः करुणासेवी कृपोन्मीलितलोचनः। स्वच्छन्दः सुन्दरः सुन्दः सुरवृन्दनिसेवितः। सर्वज्ञः सर्वदो दाता सर्वपापविनाशनः। सर्व आह्लादकरः सर्वः सर्ववेदविदां प्रभुः। वेदान्तवेद्यो वेदात्मा वेदप्राणकरो विभुः। विश्वात्मा विश्वविद्विश्व प्राणदो विश्ववन्दितः। विश्वेशः शमनस्त्राता विश्वेश्वरसुखप्रदः। विश्वदो विश्वहारी च पूरकः करुणानिधिः। धनेशो धनदो धन्वी। धीरो धीरजनप्रियः। धरासुखप्रदो धाता धुरधरान्तकरो धरः। रमानाथो रमानन्दो रसज्ञो हृदयास्पदः। रसिको रासदो रासि रासानन्दकरो रसः। राधिका राधितो राधा प्राणेशः प्रेमसागरः। नाम्नां शतं समासेन तव स्नेहात् प्रकाशितम्। अप्रकाश्यमयं मन्त्रो गोपनीयः प्रयत्नतः। यस्य तस्यैकपठनात् सर्वविद्यानिधिर्भवेत्। पूजयित्वा दयानाथं ततः स्तोत्रमुदीरयेत्। पठनाद्देव देवेशि भोगमुक्तफलं लभेत्। सर्वपापविनिर्मुक्तः सर्वदेवाधिपो भवेत्। जपलक्ष्येण सिद्धं स्यात् सत्यं सत्यं न संशयः। किमुक्तेनैव बहुना विष्णुतुल्यो भवेन्नरः।